अथ कीलकम्। अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे। सर्वमेतद्विनाय स्तोमन्त्राणामपि कीलकम्। सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः। सिद्धिञ्चुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां नित्यं स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं। स्तोत्रं वैचण्डिकाया स्तोत्रच्च गुह्यं चकारसः। समाप्तिर्न च पुण्यस्य तां यथा वन्नियन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। यो निष्कीलां विधायैनां नित्यं जपति सुस्फुटं ससिद्धः सगणः सोऽपि गन्धर्वो जायते वने। न चैवाप्यटतस्तस्य भयं क्वापि हि जायते। नापमृत्युवशं जाते मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। भगवत्याः कीलकस्तोत्रम् श्रीजगदम्बार्पणमस्तु।